अथ यन्त्रोद्धारकहनूमत्स्तोत्रम् नमामि मामिदूतम् रामस्य सुखदम् च सुरद्रुमम् पीनवृत्तमहाबाहुम् सर्वशत्रुनिवारणम् नानारत्नसमायुक्तकुण्डलादिविराजितम् सर्वदाभीष्टदातारम् सताम् वै दृढमाहवे वासिनम् चक्रतीर्थस्य दक्षिणस्थगिरौ सदा तुङ्गाम्भोधितरङ्गस्य वाते न ना परिशोभिते नानादेशागतैः सद्भिः सेव्यमानम् नृपोत्तमैः धूपदीपादिनैवेद्यैः पञ्चखाद्यैः स्वशक्तितः व्रजामि हनुमन्तम् हेमकान्तिसमप्रभम् व्यासतीर्थयतीन्द्रेण पूजितं च विधानतः त्रिवारम् यः पठेन्नित्यम् स्तोत्रम् भक्त्या द्विजोत्तमः वाञ्छितं लभते भीष्टं षण्मासाभ्यन्तरे खलु पुत्रार्थी लभते पुत्रं यशोऽर्थी लभते यशः विद्यार्थे लभते विद्यां धनार्थे लभते धनम् सर्वथा मास्तु सन्देहो हरिः साक्षी जगत्पतिः यः करोत्यत्र सन्देहम् स याति नरकम् ध्रुवम् इति श्रीव्यासराजविरचितम् यन्त्रोद्धारकहनूमत्स्तोत्रम्